श्रीमद् हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे श्रीरामरक्षास्तोत्रं जपे विनियोगः ध्यानम् ध्यायेदाजानुबाहुं धृतसरधनुषं बद्धपद्मासनस्थम् पीतं वासोऽवसानं नवकमलदलस्पद्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिळल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम् सासि तूणधनुर्पाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातुम् आविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्मजः कौशल्येयो दृशौ पातु विश्वामित्रप्रियश्रुती घ्राणं पातु मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरत स्कन्धौ दिव्यायुधः पातु भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदज्ञजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेश कटिं पातु सक्थिनि हनुमत्प्रभुः उरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतु कृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यस्सु कृती पठेत् सचिरायु सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य तरस्थाः सर्वसिद्धयः वज्रपञ्जर यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जय आदिष्टवान् यथा स्वप्ने राम रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां राम प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमौ आत्तसज्जधनुषा विशुस्पृशावक्षया रक्षणाय मम रामलक्ष्मणावग्रतः पधि सदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरधानश्च रामः पातु स लक्ष्मणः रामो सूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौशल्येयोरघुत्तमः वेदान्तवेद्यो यज्ञेश पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तः अश्वमेथाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादळश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम् काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेथसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवं ुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो न माम्यहं भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामा नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरा श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम, श्री राम, राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनाम रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम सहस्रनामतत्तुल्यं रामनाम वरा इति श्री विरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम् श्रीराम जय राम जय जय राम श्रीराम जय राम, श्री राम, जय राम। జయ జయ రామ శ్రీరామ జయ రామ జయ జయ రామ ఇలాంటి చక్కని స్తోత్రాలు అందమైన మధురమైనటువంటి అన్నమాచార్య కీర్తనలు పాటలు ఇలాంటివన్నీ కూడా మేము మరిన్ని వీడియోస్ చేయాలంటే ఎప్పుడూ చెప్తున్నట్లే మీ అందరికీ తెలుసు కదా మన ఛానల్ని మీరు మాత్రం చూడడమే కాకుండా పాటలు సంగీతం భక్తి సంపద అంటే ఇష్టం ఉన్న ప్రతి ఒక్కరికి కూడా మన సంగీత సాధనాంజలి ఛానల్ని అలాగే సింగ్ విత్ గీతాంజలి ఛానల్ని షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయండి బెల్ బెల్లైకాన్ని క్లిక్ చేయండి తరువాతి వీడియోలు మరొక చక్కటి పాటతో మళ్ళీ తిరిగి కలుసుకుందాం